सर्वाभाविर्मुक्तो धनधान्य सुतान्विता मनुष्योन्नत प्रसारेण भविष्यति न संशयः सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते देवत्राय देवी लक्ष्मी माता नमोस्तुते शरणागतदीनार्ता परित्राणपरायणे सर्वस्यार्थे देवी नारायणी नमोस्तुते हरि ओम हिरण्यवर्णा हिरण्यं स्वर्णरजतशस्त्रदां चन्द्राहिरमयी लक्ष्मी जातवेदो मा आवाहं जातवेदो लक्ष्मीमन प्रणामि यस्यां हिरण्यां विन्देयं कामस्य पुरुषानहम् अस्य पूर्वारतमध्यात्मनाद प्रमोदिनीं श्रीहदेवीं हरे श्रीमान् देवी जुहरातां काशोमस्थिता हिरण्यप्रकारा मात्रा ज्वलन्ति रिक्तात्रिपुण्टिं पद्मे स्थितां पद्मवर्णा कामिहोपवे श्रियां चन्द्राप्रभावसायवसा ज्वलन्ति श्रीरन्लोके जीवजुष्टामुदारम् पद्मनीं शरणं प्रपद्य लक्ष्मीं नसताम्बरे आदित्यवर्णे तत्सोऽधि जातो बृहस्पतित्वः विरुद्धोऽस्तविल्लभः तस्य फलानि तपसा नन्दतो आर्या अन्तरायाच्च ब्रह्मा लक्ष्मीः उपेतु मा देवसखः ततश्च मन्नासः प्रादुर्भूतोऽस्मि राष्ट्रस्मिन् कृतिविनोमुदीं ददातु मे शुक्तिपासामलां ज्येष्ठां लक्ष्मी नसाम्यहम् अभूतिं समृद्धिं च सर्वानिर्गुणमेघात् गन्धत्वारानुरादर्शा नित्यपुष्टां परेश्वरीं ईश्वरीं सर्वभूतानां तामिहोपवे श्रियं मनसः काममास्तुति वाचा सत्यं सीमहे पशूनां